नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। आदि शिव समारंभां शंकराचार्य मध्यमां अस्मदाचार्य पर्यन्तां वंदे गुरु परंपरां। परमादरणीयानां सर्वतंत्र स्वतंत्राणां श्री गौरी केदारेश्वर स्वरूपाणां अस्मद्विद्या गुरूणां चरणारविन्दयोः साष्टांगं प्रणम्य पूज्यानां पूतान्तःकरणानां अध्यापनैक व्रतानां अनेकेषु शास्त्रेषु कृतभूरि परिश्रमाणां स्वामी चरणानां पादपद्मयोश्च सश्रद्धं साष्टांगं प्रणम्य उपस्थितान् विदुषश्च प्रणम्य अद्यतनं व्याख्यानं प्रारभ्यते। पूर्वतने व्याख्याने अर्थवत्व विचारे एतत् संज्ञा फलभूतेतर स्वादिस्वसर्वनामस्थाने इति शास्त्रविहित पदत्वानाश्रय सुप्तिंगन्तं पदम इति शास्त्रविहित पदेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् एतादृशार्थवत्व स्वीकारे पंचगव धन घटक पंचगव इति टजन्तस्यापि अर्थवत्वेन प्रातिपदिकत्वापत्तिः प्रदत्तासीत्। तद्दोषवारणाय अर्थवत्वं पुनः परिष्कृतञ्चार्थवत्वम् एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय पदेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम् एतादृशार्थवत्व स्वीकारे पंचगव धन घटक पंचगव इत्यस्य प्रातिपदिकत्वापत्तिः न भवति, यतोहि एतस्य पंचगव धन घटक पंचगव इत्यस्य प्रातिपदिक संज्ञा तत्फलभूत प्रत्ययः उत्पत्स्यमान सुप्रत्ययः तदितरः
अथ च स्ववृत्ति संज्ञानाश्रय घटः यतो हि पंचगव स्ववृत्ति संज्ञाश्रय एव भवति, अनाश्रयः न वर्तते। स्वं पंचगव इति तद्वृत्ति संज्ञा तत्पुरुष समास संज्ञा तदाश्रयः एव पंचगव वर्तते। स्ववृत्ति संज्ञानाश्रयः पंचगव इति न वर्तते, अपितु समासा घटकः कश्चन उदासीन शब्दः घटादिः ग्राह्यः। एवंच एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय पदम उदासीन घटादीति पदम तदितरत् धन इति पदम तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वं पंचगव इत्यस्य वर्तते। अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं न वर्तते। अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं नास्ति इत्यस्य तादृश समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं नास्ति। अर्थात एतत् संज्ञा फलभूतेतर स्ववृत्ति पदत्व स्ववृत्ति संज्ञानाश्रय पदेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं पंचगव इत्यस्य न वर्तते। अतः तस्य अर्थवत्वापत्तिः नास्ति। इदानीम् उत्तर पदे परत एव समास विधान सामर्थ्यात् पंचगव इत्यस्य उत्तर पद धनरूपोत्तर पद समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वं वर्तते। धनरूपम् उत्तरपदन्तु एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय घटादिपदेतर भवति। अतः तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वस्य पंचगव इत्यत्र सत्वेन न दोषः। किन्तु एवं परिष्कारे क्रियमाणेपि कुंभकार इत्यस्य प्रातिपदिक संज्ञा न स्यात्। कुंभकार इति प्रयोगस्य सिद्धि प्रकारः ह्यस्तने व्याख्याने उक्तमासीत्। अतः अत्र पुनः नोच्यते। किंच भवन्तः सर्वे विद्वांसः जानन्त्येव। अतः केवलं कथं दोषः अस्ति इति किंचित् प्रतिपादयामि। अत्र कुंभकार इत्यत्र द्वे वृत्ति स्तः, समास वृत्तिः अपरा च कृद वृत्तिः। एवंच कुंभकार इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता। अतः एतत् पदेन कुंभकार इत्यस्य ग्रहणम्। एतस्य कुंभकार इत्यस्य प्रातिपदिक संज्ञा फलभूतः उत्पत्स्यमान सुप्रत्ययः तदितरः। अथ च स्ववृत्ति संज्ञानाश्रय अनाश्रयः घटादिः वृत्ति अघटक घटादिः। यतो हि अत्र कुंभ इत्यस्य
उपपद संज्ञापि वर्तते। अतः कुंभकार इत्यत्र समास संज्ञापि अस्ति। अतः स्ववृत्ति संज्ञानाश्रय इत्यनेन कुंभ इत्यस्य कुंभकार इत्यस्य वा ग्रहणं कर्तुं न शक्यते। कुंभ शब्दे उपपद संज्ञायाः सत्वात् कुंभकार शब्दे समास संज्ञायाः सत्वात् अतः स्व प्रातिप एतत् संज्ञा फलभूतेतरः स्ववृत्ति संज्ञानाश्रयः शब्दः वृत्त्य घटकः उदासीनः घटादिः तद तादृश पदेतरं पदेतरत् कुंभ इति तत्समभिव्यहारापेक्षया एव कुंभकार इत्यस्य लोके अर्थ विषयक बोधजनकत्वम् अस्ति। अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं न वर्तते। पूर्व पक्षी किं कथयति किं चिन्तयति यत् यथा भवद्भिः पंचगव धन इत्यत्र पंचगव इत्यस्य अर्थवत्ववारणाय यः सरणिः आश्रितः स एव सरणिः कुंभकार इत्यत्र अर्थवत्वाभाव संपादनाय प्रतिपाद्यते। तत्र पूर्व एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय इत्यनेन घटादेः ग्रहणं कृतमासीत्। तदितरत् पदं धन इति पदं तत्समभिव्यहारापेक्षया लोके अर्थ विषयक बोधजनकत्वम् अस्ति इति कृत्वा पंचगव इत्यत्र अर्थवत्वं नायाति। तमेव सरणिम् आश्रित्य कुंभकार इत्यत्रापि अर्थवत्वं नास्ति इति पूर्वपक्षी प्रतिपादयति। तथा हि एतत् संज्ञा फलभूतेतरः स्ववृत्ति संज्ञानाश्रयः उदासीनः वृत्त्यघटकः घटादिः तदितरत् कुंभ इति तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वं वर्तते। अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं नास्ति। अतः अत्र अर्थवत्वं न स्यात्। अर्थवत्वाभावे प्रातिपदिक संज्ञा न स्यात्। प्रातिपदिकत्वाभावे स्वादुत्पत्तिः न स्यात्। एवञ्च कुंभकारः गच्छति इत्यादौ तिङतिङः इति सूत्रेण निघातः न स्यात्। अथ च कुंभकारेय इत्यापद्येत इति उत्तर शेखर ग्रन्थासंगतिश्च स्यात्। तस्मात् कुंभकार शब्दे अर्थवत्वं वक्तव्यम्। तच्च न सिद्ध्यति इति पूर्वपक्षी शंकां करोति। अस्याः शंकायाः निरासाय सिद्धांती लक्षणे पूर्वपदेतरत्वमपि निवेश्यते। समभिव्याहृत पदार्थे पूर्वपदेतरत्वमपि निवेश्यते। तथा च इदानीं लक्षणस्वरूपं कीदृशं भवति? एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय पदेतर पूर्वपदेतर समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। यद्यपि कुंभ शब्दे एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय
घटादिपदेतरत्वम् अस्ति किंतु पूर्वपदेतरत्वं न वर्तते यतोहि उपपद समासस्य पूर्वपदं कुंभ एव पदं वर्तते तर्हि तत्र यदि पूर्वपदत्वम् अस्ति चेत् पूर्वपदेतरत्वं स्थातुं न शक्नोति इति कृत्वा पूर्वपदेतर शब्देन उदासीनः पटादिरेव ग्राह्यः तथा च एकवारं लक्षणसमन्वयं करोमि एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय घटादिः पदं तदितर पूर्वपदेतर पदं पटादिः तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वं कुंभकार इत्यस्य वर्तते अतः तस्य अर्थवत्वेन प्रातिपदिकत्वं सेत्स्यति कुंभकार इत्यत्र अर्थवत्वम् अस्ति इति समाधानं जातम् अद्यतन व्याख्याने इदानीं नूतना कोटिः आरभ्यते सैकति जी आं महोदय कति कोटयः अभवन् 80 80 कोटयः अभवन् अस्तु सम्यक् सम्यक् तर्हि अद्य श्वश्च वक्ष्यामि तदा 100 भविष्यति एवं खलु आम् आचार्य हाँ तर्हि अद्य गणनां कुर्वन्तु आम् अद्यतन व्याख्यानस्य प्रथमा कोटिः यत् तथार्थवत्व स्वीकारेपि एधया मासतुः कल्पम् एधया मासतुः कल्पम् इति प्रयोग घटक आसतुः कल्प इत्यस्य प्रातिपदिक संज्ञा न स्यात् कथम अर्थवत्वाभावात् तथा ही आसतु कल्प इत्यस्य प्रातिपदिक संज्ञा चिकीर्षिता तर्हि एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय पदेतर स्ववृत्ति संज्ञानाश्रय पदम घटादिः पदम तदितर पूर्वपदेतर एधाम इति यतोहि एधाम इत्यत्र स्ववृत्ति संज्ञानाश्रयत्वम् अस्ति इति वक्तुं न शक्यते यतोहि एधाम इत्यस्य प्रातिपदिक संज्ञायां ततः सुबुत्पत्तौ अव्ययादाप सुपः इति सूत्रेण सुपः लुकि कृतेपि पाणिनी संकेत संबंधेन तत्र पदवत्वम् अस्त्येव सुप्तिङन्तं पदम् इति शास्त्रेण पद संज्ञायाः विहितत्वात् अतः स्ववृत्ति संज्ञाश्रयत्वं संज्ञानाश्रयत्वं तत्र न वक्तुं शक्यते तस्मात् एतत् संज्ञा फलभूतेतरः स्ववृत्ति संज्ञानाश्रय घटादिपदेतर पूर्वपदेतर एधामिति तत्समभिव्यहारापेक्षया एव लोके अर्थ विषयक बोधजनकत्वं वर्तते अनपेक्षया लोके अर्थ विषयक बोधजनकत्वं नास्ति इति कृत्वा
आसतु कल्प इत्यस्य प्रातिपदिक संज्ञा न स्यात्। प्रातिपदिकत्वाभावे सुबुत्पत्तिः न स्यात्। तस्य अमादेशाभावेन, तस्य स्थाने अमादेशाभावेन एधया मासतुः कल्पम् इति प्रयोगस्य सिद्धिः न स्यात् इति पूर्वपक्षी प्रथमां कोटिं करोति। तदुपरि सिद्धांती समाधानं वदति यत् अत्र प्रथमं यत् पदं वर्तते लक्षणे वारद्वयं पदस्य निवेशः। अत्र प्रथमतया स्ववृत्ति संज्ञानाश्रय पदेतर पूर्वपदेतर इति अस्ति खलु। तर्हि पूर्वपदम् इत्यत्रापि पदं प्रविष्टं वर्तते, एवञ्च पदेतर इत्यत्र यत् पदम् अस्ति तत्रापि पदं प्रविष्टमस्ति। तर्हि पदेतर इत्यत्र भेदस्य प्रतियोगी भूते पदे स्ववृत्ति संज्ञानाश्रयत्वम् इति एकं विशेषणम् इदानीं पर्यन्तं दत्तं वर्तते। स्ववृत्ति संज्ञानाश्रयत्वम्। इदानीं द्वितीयमपि विशेषणं पदे, अत्र पदे स्ववृत्ति संज्ञानाश्रयत्वम् इति एकं विशेषणं दत्तं वर्तते। पदेतरत्वम् इत्यत्र पदं कीदृशं ग्राह्यं? स्ववृत्ति संज्ञानाश्रयत्व विशिष्ट पदम् इति ग्राह्यम् अस्ति। इदानीं लक्षणे स्वादिस्वसर्वनामस्थानेषु इति शास्त्र विहित पदत्वानाश्रयत्वस्यापि निवेशः क्रियते। पूर्वस्मिन् कल्पेपि निवेशः आसीत्, किन्तु पंच गवधन इत्यत्र दोषवारणाय स्ववृत्ति संज्ञानाश्रयत्वमेव पदे निवेशितमासीत्। ततः पूर्वं स्वादिस्वसर्वनामस्थानेषु इति शास्त्र विहित पदत्वानाश्रयत्वस्य निवेशः आसीत्, किन्तु पंच गवधन इति वाक्य घटक समास घटक पंच गव इत्यस्य प्रातिपदिक संज्ञा अर्थवत्वात् प्रातिपदिक संज्ञा वारणाय एव स्ववृत्ति संज्ञानाश्रयत्वस्य निवेशः कृतः आसीत्। तर्हि अत्र लक्षणस्वरूप यदा स्वादिस्वसर्वनामस्थानेषु इति पदत्वानाश्रयत्वस्य निवेशः क्रियते तदा लक्षणस्वरूपं भवति एतत् संज्ञा फलभूतेतर यह स्वादिष्वसर्वनामस्थानेषु इति सूत्र विहित पदत्वानाश्रय पूर्वपदेतर स्ववृत्ति संज्ञानाश्रय पदेतर तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम्। अर्थात स्वादिस्वसर्वनामस्थानेषु इति शास्त्र विहित पदत्वानाश्रयत्वं पूर्वपदे विशेषणम् इत्युक्ते द्वितीयं यत् पदं वर्तते पूर्वपदम् अस्ति तत्र विशेषणं। प्रथमे पदे तु स्ववृत्ति संज्ञानाश्रयत्वम् इति विशेषणं वर्तते। द्वितीयं यत् पूर्वपदम् अस्ति तत्र स्वादिष्वसर्वनामस्थानेषु इति शास्त्र विहित पदत्वानाश्रयत्वम् इति विशेषणम्। इदानीं विशेष्य विशेषण भाव व्यत्यासेनापि भवन्तः लक्षणं वक्तुं शक्नुवन्ति।
यथाक्रमं यथा पूर्वम् उक्तमासीत् तद्रीत्या यदि उच्यते तर्हि लक्षणस्वरूपम् एवं भवति। एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय पदेतर स्वादिश्व सर्वनाम स्थानेषु इति शास्त्र विहित पदत्वानाश्रय पूर्व पदेतर तत्समभिव्यहारानपेक्षया लोके अर्थ विषयक बोधजनकत्वम् अर्थवत्वम्। तर्हि अत्र एधाम इत्यत्र स्वादिस्व सर्वना एधाम इत्यस्य स्वादिस्व सर्वनाम स्थानेषु इति शास्त्रेण पदसंज्ञा न विहिता वर्तते। अतः यद्यपि एधाम अयं शब्दः स्ववृत्ति संज्ञाश्रयः, किन्तु स्वादिस्व सर्वनाम स्थानेषु इति शास्त्र विहित पदत्वानाश्रयः अपि एधाम अयं शब्दः भवति। एवञ्च एतत् संज्ञा फलभूतेतर स्ववृत्ति संज्ञानाश्रय पदेतर स्वादिस्व सर्वनाम स्थानेषु इति शास्त्र विहित पदत्वानाश्रय पूर्व पदम एधाम इति तदितर घटपटादि तत्समभिव्यहारानपेक्षया एव लोके अर्थ विषयक बोधजनकत्वमस्ति। अपेक्षया तादृश समभिव्यहारापेक्षया लोके अर्थ विषयक बोधजनकत्वम् आसतुः कल्पम् इत्यस्य नास्ति। अतः अत्र अर्थवत्वानुपपत्तिः दातुं न शक्यते इति प्रथमा कोटिः। इतः परम् अर्थवत्व परिष्कारे यद्यपि विचाराः अवशिष्टाः वर्तन्ते, किन्तु कालः न्यूनः अस्ति। अद्य अस्ति, पुनः श्रीचरणैः अहं सूचितः श्वः मम 20 निवेशपर्यन्तं व्याख्यानं भविष्यति इति कृत्वा अद्य तु अहं चिन्तयामि 10 कोटयः स्युः, इतोपि 9 कोटयः अवशिष्टाः वर्तन्ते। तर्हि अथ च धातु पर्युदासः अपि अवशिष्टः वर्तते। तर्हि अर्थवत्वे तो काश्चन कोटयः अभवन्, धातु पर्युदासेपि काश्चन कोटयः स्युः। तर्हि अर्थवत् सूत्रे धातु पर्युदासः कृतः वर्तते। अत्र पूर्वपक्षे द्वितीया कोटि पूर्वपक्षे आशंकते यत् अधातुः इति निर्देशः न संगतः, यतोहि अधातु इति शब्दस्वरूपम् इत्यस्य विशेषणं वर्तते। एवञ्च यथा अर्थवद् इति विशेषणं शब्दस्वरूपस्य आसीत्, तत्र विशेष्यानुरोधात् नपुंसक लिंगम् अभवत्, तदवत् अत्रापि विशेष्यानुरोधात् नपुंसक लिंगेनैव भाव्यं न तु पुंस्त्वेन। एवञ्च अर्थवद धात्व प्रत्यय प्रातिपदिकम् एतादृशं सूत्रस्वरूपं स्यात्, न तु अर्थवद धातुर प्रत्ययः प्रातिपदिकम्। तदा सिद्धान्ती वदति यत् अत्र नए तत्पुरुष समासः वर्तते। यद्यपि असति विशेषानुशासने विशेष्य विशेषण वाचक पदयोः समान वचनकत्व समान लिंगकत्व नियमः अस्ति। यदि किंचित विशेषानुशासनं न भवति तर्हि
विशेष्य विशेषणवाचक पदयोः समानवचनकत्व समानलिङ्गकत्व नियमः। अतएव सुन्दराः घटः इत्यस्य न साधुत्वं, सुन्दराणि घटाः इत्यस्यापि न साधुत्वं। किन्तु यत्र विशेषानुशासनं भवति तत्र विशेष्य विशेषणवाचक पदयोः असमानवचनकत्वं असमानलिङ्गकत्वं च भवति। यथा शतं ब्राह्मणाः, अत्र विंशत्याद्याः सदैकत्वे इति विशेषानुशासनानुरोधात् शतमित्यत्र एकवचनं क्लीवत्वं च भवति। तथापि शतं ब्राह्मणाः इत्यादि प्रयोगाणामपि साधुत्वं। तदवत् न धातुः अधातुः इति नय तत्पुरुष समासे परवल्लिंग द्वंद्व तत्पुरुषयोः इति विशेषानुशासनेन परपदस्य धातुपदस्यैव लिंगं समस्ते पदे अनेनानुशासनेन शास्यते। तथा च अधातुः इत्यस्य शब्दस्वरूप विशेषणत्वेपि तत्र पुंस्त्वम् एव भवति। अतः अधातुः इति पुंस्त्वेनैव निर्देशः भगवता भाष्यकृता कृतो वर्तते। तदुपरि पूर्वपक्षे तृतीयां करोति यत् अधुना परवल्लिंग द्वंद्व तत्पुरुषयोः इत्यनुशासनमेव न वर्तते। कथं? यथोत्तरं मुनीनां प्रामाण्यम् इति नियमेन भाष्यकारस्यैव सर्वतो प्रामाणिकत्वात् भाष्यकारैः लिंगमशिष्यं लोकाश्रयत्वात् लिंगस्य इत्युक्तम्। अर्थात लिंग विधायकानि शास्त्राणि न कर्तव्यानि लिंगस्य लोकाश्रयत्वात्। तथा च भाष्यकार मते सर्वस्यापि लिंग विधायक शास्त्रस्य असत्वेन परवल्लिंग द्वंद्व तत्पुरुषयोः इति लिंग विधायक शास्त्रस्यापि असत्वेन तादृश अनुशासन बलात् अत्र पुल्लिंग निर्देशः इति भवद्भिः सिद्धान्तिभिः वक्तुं न शक्यते। अतः असति विशेषानुशासने विशेष्य विशेषणवाचक पदयोः समानवचनकत्व समानलिङ्गकत्व नियमेन अत्र नपुंसकलिङ्गेनैव भाव्यं न तु पुंस्त्वेन। तदा सिद्धान्ती समाधानं ददाति यत् सत्यं तथापि विशेषानुशासनस्य असत्वेपि अत्र क्लीवत्वं वक्तुं न शक्यते। कथं? न धातुः अधातुः इत्यत्र द्वौ नयः विषये आरोपितत्वं नयर्थः अयमपि एकः पक्षः वर्तते। तर्हि अधातु इत्यस्य आरोपित धातुत्ववान् अयमर्थः। एवञ्च धातुत्वारोपः कुत्र? धातु भिन्ने एव अर्थवत् शब्दस्वरूपे। यत्र धातुत्वं स्वतः सिद्धं तत्र आरोपं प्रति सिद्धेः प्रतिबन्धकत्वात् आरोपः कर्तुं न शक्यते। एवञ्च धातु भिन्ने शब्दस्वरूपे एव
धातुत्वस्य आरोपः। तथा च नयः आरोपितत्वार्थकत्वपक्षे अधातु इत्यस्य आरोपित धातुत्ववान् अयमर्थः। अस्यांच स्थितौ धातुपदम् अजहल्लिङ्गं वर्तते। शब्दाः द्विविधाः, केचन शब्दाः लिङ्गं जहति, केचन शब्दाः लिङ्गं न जहति, यथा मित्र शब्दः। उत्तम महोदयः मम मित्रम्। मित्रम् इति नपुंसकलिङ्गे एव वर्तते। उत्तम महोदयः यद्यपि उत्तम महोदयः अयं शब्दः यद्यपि पुंसि, तथापि मित्रम् इति तु नपुंसके एव वर्तते। रमा मम मित्रम्। अत्र विशेष्य विशेषण भावसत्त्वेपि समानलिङ्गकत्वं न भवति। तदनुरोधेन जहल्लिङ्गस्थले एव विशेष्य विशेषणवाचक पदयोः समान लिङ्गकत्व नियमः वक्तव्यः। भिन्नार्थे तु मित्र शब्दस्य पुंस्त्वं संभवति। यदा मित्र शब्दः पुंसि वर्तते तस्य सूर्यः अर्थः, न तु सखा। एवं खलु? तथा च अत्र धातु शब्दः अजहल्लिङ्ग लिङ्गकः वर्तते। धातु शब्दः स्वकीयं लिङ्गं न जहाति मित्र शब्दवत्। तर्हि यथा उत्तम महोदयः मम मित्रम् इत्यत्र विशेष्य विशेषण भावसत्त्वेपि विशेष्य विशेषण वाचक पदयोः न समान लिङ्गकत्व नियमः, तदवत् अत्रापि धातुपदस्य अजहल्लिङ्गकत्वेन अत्रापि विशेष्य विशेषणवाचक पदयोः समानलिङ्गकत्वं नास्ति, अपितु पुंस्त्वमेव विशेषणवाचक पदस्य। अतएव अधातुः इति निर्देशः भगवता पाणिनिना कृतो वर्तते। इदानीं प्रश्नः, धातुपर्युदासस्य किं प्रयोजनम्? अधुना धातुपर्युदासः मास्तु, तदा पूर्वाचार्यैः भट्टोजिदीक्षितादि प्रभृतिभिः आचार्यैः अधातु इति किम् अहन् इत्यत्र न लोपो मा भूत् इत्युक्तम्। तस्य अयम् आशयः, धातुपर्युदासाभावे अहन् इत्यस्यापि प्रातिपदिकत्वात् पदत्वाच्च न लोपः प्रातिपदिकान्तस्य इति सूत्रेण न लोपापत्तिः स्यात्। तद्दोषवारणाय धातुपर्युदासः कर्तव्यः। अधुना कथम् इदं संगच्छते? तर्हि संज्ञाशास्त्राणां विषये द्वौ पक्षौ स्तः। कार्यकालपक्षः यथोद्देशपक्षश्च। यथोद्देशपक्षे तिवादित्पत्तेः प्रागेव हन् इत्यवस्थायां हन् इत्यस्य हन् इत्यस्य प्रत्यय भिन्न प्रत्ययांत तदादि भिन्नार्थवत् शब्द स्वरूपत्वात् प्रातिपदिक संज्ञा स्यात्। यद्यपि अत्र प्रातिपदिक संज्ञायाम् इदानीं न प्रातिपदिक संज्ञायाः इदानीं न प्रयोजनम्, किन्तु कैयटाचार्याणां मते भविष्यति किंचित् अनेन प्रयोजनम् इति ज्ञानमात्रेण संतुष्यत् यथा श्रुतग्राहि प्रतिपत्र्यपेक्षोऽयं पक्षः। तर्हि यद्यपि इदानीं प्रातिपदिक संज्ञायाः किंचित् प्रयोजनं नास्ति, तथापि
अग्रे किंचित प्रयोजनं भविष्यति इति ज्ञानमात्रेणैव इदानीमपि अर्थवत् सूत्रे धातु परियुदासा भावे प्रातिपदिक संज्ञा प्रवर्तयिष्यते यथोद्देश्य पक्षे। तथा च ततः लङि तिपि सपि अडागमे कृते इकार लोपे तकार लोपे अहन इति जाते हन इत्यस्य या प्रातिपदिक संज्ञा तस्याः संज्ञायाः केनचित् शास्त्रेण अनिवर्तनात् सा संज्ञापि इदानीं वर्तते। एवञ्च अहन इत्यस्य पद संज्ञापि अस्ति। तर्हि हन इत्यस्यैव अयम् अडागमः जातः। अतः यदागम परिभाषया हन ग्रहणेन अडविशिष्टस्य अहन इत्यस्यापि ग्रहणात् अहन इत्यस्यापि प्रातिपदिकत्वम् अस्ति, पदत्वं च वर्तते। अतः नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपापत्ति स्यात्। तद्दोषवारणाय धातु पर्युदासः कर्तव्यः। यदा धातु पर्युदासः क्रियते तदा हन इत्यस्य धातु भिन्नत्वाभावात् प्रातिपदिक संज्ञा न भवति। अतः अहन इत्यत्र नकार लोपः नास्ति इति सिद्धांतिना समाधानं दत्तम्। मयंक जी, मयंक जी, जी गुरुजी। कोटेः गणना कर्तव्या। एवम् इदानीं पर्यन्तं चतुर्थी कोटिः इदानीं सम्पन्ना। इदानीं पंचमी कोटिः। तदुपरि पूर्वपक्षी आशंकते यत् अहन इत्यत्र नलोपवारणाय धातु पर्युदासः नावश्यकः। अधुना नलोपः केन शास्त्रेण प्रतिपाद्यते? नलोपः प्रातिपदिकान्तस्य इति शास्त्रेण। एवञ्च नलोपाभावाय धातु पर्युदासः नावश्यकः। कथं? नलोपः प्रातिपदिकान्तस्य इति शास्त्रस्य स्थाने नलोपः अतिङ् इति न्यासः क्रियते। नलोपः अतिङ् इति न्यासः क्रियते। नलोपः प्रातिपदिकान्तस्य इत्यस्य स्थाने नलोपः अतिङः इति न्यासः क्रियते। इदानीं तस्य कः अर्थः? यत् तिङन्त भिन्नस्य नकार रूप नकारस्य अन्तावयवस्य लोपः। अहन इत्यत्र तिङन्तत्वम् अस्ति न वा? अस्ति। अतः तिङन्त भिन्नम् अहन इति न भवति। यत्र न लोपः प्रतिपादनीयः डण्डिन् इत्यत्र, तर्हि डण्डिन् इति तिङन्त भिन्नं भवति। अतः तदवयवस्य अन्त्यस्य नकारस्य लोपः न लोपः अतिङः इति शास्त्रेण भविष्यति। अहन इत्यत्र न लोपः न भविष्यति। एवञ्च अस्मिन् इदानीं न लोपः प्रातिपदिकान्तस्य इति शास्त्रस्य स्थाने न लोपः अतिङः इति न्यासे लाघवमस्ति। धातु पर्युदासः अपि न कर्तव्यः। तस्मात् महद् लाघवम् अस्ति। तर्हि धातु पर्युदासः भगवता किमर्थं कृतः इति पूर्वपक्षी आशंकते। तस्य समाधानं सिद्धांती ददाति यत् नलोपः अतिङः इति न्यासः क्रियते। तर्हि अस्य न्यासस्य सार्थक्यं कदा स्यात्? यदा नलोपः प्रातिपदिकान्तस्य इति सूत्रेण यत्र यत्र नलोपः साध्यते तत्र सर्वत्रापि नलोपः अतिङ् इति शास्त्रेण नलोपः स्यात्। तदा एव नलोपः अतिङः इति
शास्त्रेण नलोपः प्रातिपदिकान्तस्य इति शास्त्रस्य गतार्थत्वात् लघुभूतत्वाच्च नलोपः अतिङः अयं न्यासः एव स्वीकार्यः। किन्तु तथा न भवति। कथं? नलोपः अतिङः इति न्यासे एधेरन् पचेरा इति प्रयोगस्य सिद्धि न स्यात्। कथं? अयं प्रयोगः कथं भवति? एधेरन् पचेरन् यस्मिन् व्यापारे सः व्यापारः एधेरन् पचेरा आख्यातम् आख्यातेन क्रियासातत्ये इत्यनेन समासः। समासत्वात् प्रातिपदिक संज्ञा सुबुत्पत्तिः एवंच उपधा दीर्घः सुलोपः नलोपः तदा एधेरन् पचेरा इति रूपम्। इदानीं नलोपः अतिङः इति न्यासेन एधेरन् पचेरान् इत्यवस्थायां नलोपः न स्यात्। यतोहि पचेरान् इत्यत्र यः नकारः स तिङन्तावयवः एव वर्तते। एकदेश विकृतमनन्यवत् इति न्यायेन पचेरान् इति तिङन्तमेव अस्ति, तिङन्त भिन्नं न वर्तते। तस्मात् तदवयवस्य नकारस्य लोपः न स्यात्। अतः एधेरन् अतः नलोपः अतिङ् इति न्यासः कर्तुं न शक्यते। तदा पूर्वपक्षी वदति यत् भवद्भिः नलोपः अतिङः इति न्यासस्य अव्याप्तिरूपः दोषः एधेरन् पचेरा इत्यत्र सत्वं प्रतिपादितं। तदनुरोधात् नलोपः अतिङ् इति न्यासः कर्तुं न शक्यते। किन्तु तन्न समीचीनं। यतोहि यद्यपि पचेरान् एधेरन् इति तिङन्तं, तथापि नलोपः अतिङः इति न्यासस्य न केवलं तिङन्त भिन्नावयवस्य नकारस्य अन्त्यस्य नकारस्य लोपः अयमर्थः, अपितु अत्र प्रत्यय ग्रहणे यस्मात् स विहितस्तदादेश तदन्तस्य ग्रहणम् इत्यनया परिभाषया तदाद्यंसस्य उपस्थितेः सत्वात् तिङन्त तदादि भिन्नस्य अन्तावयवस्य नकारस्य लोपः अयमर्थः करिष्यते। तर्हि एधेरन् पचेरान् इति तिङन्त तदादि न वर्तते। पचेरन् इत्यस्य तिङन्त तदादित्वेपि एधेरन् इत्यस्य तिङन्त तदादित्वेपि एधेरन् पचेरान् इति तिङन्त तदादिः नास्ति। तिङन्त तदादिः कथं न वर्तते इति भवद्भिः ज्ञायते। बहुधा तिङन्त तदादि इत्युक्ते तिङ् प्रत्ययः अन्ते, तस्य प्रकृतिः आदौ, यस्य समुदायस्य स एव समुदायः तिङन्त तदादि। अत्र झ प्रत्ययः यदि स्वीक्रियते पचेरन् इत्यत्र, तर्हि तस्य प्रकृतिः वर्तते पच्, स आदौ नास्ति, मध्ये वर्तते। यदि
एधरन् इत्यत्र झ प्रत्ययः स्वीक्रियते तर्हि स प्रत्ययः अस्य समुदायस्य अन्ते नास्ति, अतः एधेरन् पचेरान् अयं समुदायः न तिङन्त तदादिः। एवञ्च तिङन्त तदादि भिन्नं भवति एधेरन् पचेरान् इति। तस्य अन्तावयवः नकारः अस्ति, अतः अत्रापि नलोपः अतिङः इति शास्त्रेण नलोपः भविष्यति। तथा च एधेरन् पचेरा इति इष्टस्य प्रयोगस्य सिद्धिः भविष्यति। अतः नलोपः प्रातिपदिकान्तस्य इति शास्त्रस्य स्थाने नलोपः अतिङः इति न्यासकरणेपि न दोषः। तथा च अहन् इत्यत्र धातु परिउदासा भावेपि नकार लोपापत्तिः नास्ति, तर्हि धातु परिउदासः किमर्थं भगवता पाणिनिना कृतः इति पूर्वपक्षी कोटिंग करोति। तदा सिद्धांतिना उच्यते अहन् यस्मिन् व्यापारे, अहन् यस्मिन् व्यापारे स व्यापारः आहन्, अहन् यस्मिन् व्यापारे स व्यापारः आहन् इति अस्ति। एवञ्च आहन् सु इत्यवस्थायाम् उपधा दीर्घः यदा भवति, सुलोपः यदा भवति, तदा आ हा न इत्यवस्थायां नकार लोपे कृते आहा व्यापारः इति प्रयोगः सिद्ध्यति। इदानीं आ हा न इत्यवस्थायां नलोपः अतिङः इति न्यासेन अत्र नकार लोपः न स्यात्। कथं? आहान् आहा न अयं समुदायः तिङन्त तदादि एव वर्तते। कथं तिङन्त तदादिः? अहन् इत्यत्र तिङन्त तदादित्वम् अस्ति। एवञ्च अहन् समासे जाते अहन् इति स्थिते समासे संहितायाः नित्यत्वेन अत्र अकः सवर्णे दीर्घः इति सूत्रेण सवर्ण दीर्घे कृते आहन् इति जाते अत्र परादिवत् भावेन आहन् इत्यत्र तिङन्त तदादित्वम् अतिदिश्यते। तथा ही एकादेशस्य यः परस्थानी अहन् इत्यत्र अकारः, तद् घटितः यः समुदायः अहन् इति, तद्वृत्ति ये धर्माः तिङन्त तदादित्वरूपः धर्मः, सधर्मः एकादेश विशिष्टेपि अतिदिश्यते। अयमेव अर्थः अन्तादिवच्च इति शास्त्रेण बोध्यते। एकादेशस्य यः पूर्वस्थानी यश्च परस्थानी तद् घटितः यः समुदायः, तद्वृत्ति ये धर्माः ते धर्माः कृतैकादेशेपि अतिदिश्यन्ते। अत्र एकादेशः सवर्ण दीर्घ रूपः एकादेशः, तस्य परस्थानी वर्तते अहन् घटक अकारः, तद् घटितः समुदायः अहन् इति, तद्वृत्ति धर्मः तिङन्त तदादित्वम्। सधर्मः एकादेश विशिष्टेपि अतिदिश्यते। एवञ्च आहान् इत्यत्र तिङन्त तदादित्वस्य अतिदेशात् आहान् अयं समुदायः तिङन्त तदादि एव वर्तते, तिङन्त तदादि भिन्नः नास्ति। अतः तदवयवस्य नकारस्य न लोपः। यथा अहन्
इति तिङन्त तदाद्यवयवस्य अन्त्यस्य नकारस्य न लोपः तद्वदेव आहान इत्यत्र तिङन्त तदाद्यवयवस्य अन्त्य नकारस्य न लोपः स्यात्। आचार्यः नस्य हाँ प्रत्ययान्त तिङन्त तदादित्व रूपस्य धर्मस्य आरोपः आ इति एकादेश विशिष्टे वर्तते उत आहा न इत्यत्र वा? अधुना एकादेश वैशिष्ट्यं स्वघटितत्व संबंधेन तर्हि स्वघटितं यथा व्यपदेशीवद् भावेन आकारः भवति तद्वत् व्यपदेशीवद् भावम् अंतरेण आहन् इति भवति न वा? नावगतम् आचार्य। अधुना एकादेश वैशिष्ट्यं केन संबंधेन? एकादेश वैशिष्ट्यं स्वघटितत्व संबंधेन वक्तव्यं खलु? एवं तर्हि स्वम् एकादेशः तद् घटितत्वम् आहन् इत्यत्र अस्ति न वा? अस्ति। तर्हि एकादेश विशिष्टः आहन् आहान् इति जातम्। एकादेश विशिष्टः आहान् इति जातम्। अवगतम् आचार्य। अवगतम्। यथा प्रार्थति इत्यत्र पदान्तरेफस्य विसर्गापत्तिः कथं दीयते स्म? यतोहि एकादेशस्य पूर्वस्थानी प्र शब्दावयव अकारः तद् घटितः समुदायः प्र इति तद्वृत्ति पदत्वम् एकादेश विशिष्टे प्रार् इत्यत्र अतिदिश्यते स्म खलु? आम्। एवञ्च पदान्तत्वं रेफे स्वतः सिद्धम् इति कृत्वा प्रार्थति इत्यत्र पदान्तरेफस्य विसर्गः तस्य ज्ञापकादिना वारणं कृतम् इति सिद्धान्तकौमुद्यां भवन्तः पठितवन्तः स्युः। एवम् एवम् आम् आचार्य। तर्हि अत्र एकादेश विशिष्टः आहन् तत्र तिङन्त तदादित्वस्य अतिदेशात् अत्र न लोपः न स्यात्। अतः न लोपः अतिङः इति न्यासः कर्तुं न शक्यते। न लोपः प्रातिपदिकान्तस्य अयमेव न्यासः कर्तव्यः। तथा च अहन् इत्यत्र न लोपः प्राप्नोति तद्दोषवारणाय धातुपर्युदासः आवश्यकः। तदा पूर्वपक्षी पुनः आशंकते यत् अधुना आहा व्यापारः अयं प्रयोगः एव न भवति। आहा व्यापारः इति प्रयोग एव न भवति। कथं अयं प्रयोगः? यत्र संघाते पूर्वो भागः पदं तस्य चेत् तर्हि समासस्यैव तेन वाक्यस्य न इति अस्ति खलु? समास ग्रहण कृत नियमः कीदृशः? यत्र संघाते पूर्वो भागः पदं तस्य भवति चेत् तर्हि समासस्यैव। हाँ, यत्र संघाते पूर्वो भागः पदं तस्य भवति चेत् समासस्यैव तेन वाक्यस्य न। अयं नियमः भगवता भाष्यकृता स्वीकृतः न वा? स्वीकृतः। स्वीकृतः। इदानीं पूर्वपक्षी कथयति यत् अयं नियमः स्वीकृतः वर्तते इत्युक्ते कृतद्धित समासाश्च इत्यत्र समासग्रहणस्य नियमार्थकत्वं भाष्यकारैः स्वीकृतं वर्तते। इदानीम् आहा व्यापारः अयं प्रयोगः भवद्भिः यथा साध्यते तद्वत् समास ग्रहणस्य नियमार्थत्वं न स्यात् अपितु विध्यर्थत्वं स्यात्। कथं? यतोहि अहन् यस्मिन् व्यापारे सः आहा व्यापारः। तर्हि अत्र आहन् इत्यत्र परादिवद्भावेन तिङन्त तदादित्वम् अतिदिष्टं खलु? केनचित् हाँ ओम आम इति वक्तव्यम्, अन्यथा प्रतिभाति मया एव उच्यते।
न अतिदिष्टम् आम्, आचार्य। उत्तिष्ठम्। अतिदिष्टं तर्हि तिङन्त तदादित्वम् अतिदिष्टं वर्तते, तर्हि प्रत्ययान्त तदादित्वमपि आगतम्। आम्, आम् तर्हि अत्र आहा आहन् इत्यत्र समासः अस्ति न वा? आख्यातम् आख्यातेन क्रिया सातत्ये इत्यत्र समासः अस्ति खलु? आम्, आम् अस्ति। अस्ति। समासः वर्तते। तर्हि अत्र प्रत्ययान्त पर्युदासस्य पूर्वसूत्रे अर्थवत् सूत्रे सत्त्वेन प्रत्ययान्त तदादि भिन्नम् अर्थवत् शब्दस्वरूपम् आहन् इति न भवति। अतः तस्य प्रातिपदिक संज्ञा अर्थवत् सूत्रेण न स्यात्। एवञ्च आहन् इति समासस्य प्रातिपदिक संज्ञा विधानार्थं समास ग्रहणं विध्यर्थमेव स्यात्, नियमार्थं न स्यात्। यतः भगवता भाष्यकृता समास ग्रहणस्य नियमार्थत्वं प्रतिपादितं वर्तते। अतः समास ग्रहण कृत समासस्य नियमार्थत्व प्रतिपादन परक भाष्य प्रामाण्यात् ईदृशानां प्रयोगानां अनुविधानमेव कल्प्यते। अन्यथा समास ग्रहणं कदाचिदपि नियमार्थं न स्यात्। आहन् इत्यादि स्थले प्रत्ययान्त पर्युदासेन प्रातिपदिकत्वस्य असत्वात् तस्य प्रातिपदिक संज्ञा विधानार्थं समास ग्रहणस्य विध्यर्थत्वमेव स्यात्, नियमार्थत्वं न स्यात्। अतः एतादृशानां प्रयोगाणाम् अनुविधानमेव कल्प्यते। तथा आचार्य वदन्तु। आहन् इत्यत्र समासः कथं भवति? आख्यातम् आख्यातेन क्रिया सातत्ये। परन्तु तत्र तु उभयमपि तिङन्तम् अपेक्षते इति नाम क्रियारूपम् अपेक्षते। अत्र आ इति कथं क्रियारूपं कथं भवति? अ इति क्रियारूपं कथं हाँ। भवति इति? अ इव आचरति इति अ। हरि ओम्, श्रूयते? मन्ये महोदय तस्य नेटवर्क समस्या भवति। अ इव आचरति इति अ। आचार क्युवन्त शब्दः अ इति। एवमेवम्, अस्तु अस्तु। अतः तस्य क्रियारूपत्वम् अस्ति। एवञ्च ईदृशानां प्रयोगानाम् अनुविधानम् एव कल्प्यते। तथा च नलोपः अतिङ् इति न्यासेपि न दोषः। तदा सिद्धान्ती कथयति यत् नलोपः अतिङ् इति न्यासकल्पे सर्वस्मिन् इत्यत्र नकारलोपापत्तिः स्यात्। अतः सर्वस्मिन् यतोहि तिङन्त तदादि भिन्नं भवति सर्वस्मिन् इति, तस्य अन्ताव्यवस्य नकारस्य लोपापत्तिः। न लोपः प्रातिपदिकान्तस्य इति न्यासकल्पे तु न लोपापत्तिः न भवति। यतोहि सर्वस्मिन् इत्यस्य प्रातिपदिकत्वं न वर्तते प्रत्ययान्त पर्युदासस्य अर्थवत् सूत्रे सत्त्वात्। पदत्वेपि सर्वस्मिन् इत्यस्य पदत्वेपि प्रत्ययान्त तदादि पर्युदासेन प्रातिपदिकत्वं तस्य न भवति। अतः नलोपः प्रातिपदिकान्तस्य इति न्यासकल्पे सर्वस्मिन् इत्यस्य न प्रातिपदिक संज्ञा, नलोपः अतिङ् इति न्यासकल्पे प्रातिपदिक संज्ञा स्यात्। तथा च सर्वस्मिन् इति तिङन्त तदादि भिन्नं भवति, तस्य अन्ताव्यवस्य नकारस्य लोपापत्तिः। अतः नलोपः अतिङः इति न्यासः कर्तुं न शक्यते। तथा च सर्वत्र न्यासः कर्तुं न शक्यते। एवञ्च नलोपः प्रातिपदिकान्तस्य अयमेव न्यासः अङ्गीकार्यः। तथा च अहन् इत्यत्र नलोपः प्राप्तः, तद्दोषवारणाय
धातुपर्युदासः कर्तव्यः। तदा पूर्वपक्षी कथयति यत् अत्र ङसिङ्योः स्मात् स्मिनौ इति सूत्रे स्मिन् इत्यत्र नकारोच्चारण सामर्थ्यात् सर्वस्मिन् इत्यादौ नकारलोपः न भविष्यति। अतः न लोपः अतिङ् इति न्यासकल्पेऽपि न दोषः। तदा सिद्धान्ती कथयति यत् सर्वस्मिन् ङसिङ्योः स्मात् स्मिनौ इति सूत्रे नकारोच्चारणस्य वैयर्थ्यं न वर्तते, तस्य अस्ति सार्थक्यम्। यदा नकारोच्चारणं सर्वथा व्यर्थं स्यात् तदा एव नकारोच्चारण सामर्थ्यात् न लोपः न भवति इति भवद्भिः वक्तुं शक्यते। किन्तु नकारोच्चारणस्य वैयर्थ्यं नास्ति, अपितु तस्य सार्थक्यं वर्तते। कुत्र? सर्वस्मिन् शयः, सर्वस्मिन् शेते इति सर्वस्मिन् शयः। अत्र सर्वस्मिन् इत्यत्र न लोपः अतिङः इति न्यासपक्षे नकारस्य लोपः स्यात्। एवञ्च सर्वस्मिन् शयः इत्यत्र सर्वस्मिन् घटक नकारस्य लोपे न लोपः प्रातिपदिकान्तस्य इति सूत्रम् अथवा तत् स्थानापन्नं न लोपः अतिङः इति सूत्रम् हलोनन्तराः संयोगः इति सूत्रापेक्षया त्रिपादिस्थं सूत्रं भवति। न लोपः प्रातिपदिकान्तस्य इति सूत्रं मन्येऽहम् अष्टमाध्याये पठितं वर्तते। अष्टमाध्यायस्य द्वितीयपादानन्तरं संख्या भवद्भिः द्रष्टव्या, मया न स्मर्यते, किन्तु त्रिपादिस्थं वर्तते। हलोनन्तरा संयोगः इति शास्त्रं तु सपाद सप्ताध्यायस्थम्, एवञ्च सपाद सप्ताध्यायस्थ शास्त्रं प्रति त्रिपादिशास्त्रस्य असिद्धत्वेन सर्वस्मिन् शय न श इत्यस्य संयोग संज्ञा स्यात्। हलोनन्तरा संयोगः, संयोग संज्ञायां संयोगे गुरु इति सूत्रेण संयोगे परतः पूर्वस्य गुरु संज्ञा। एवञ्च गुरोरन्धृतः इति सूत्रेण विकल्पेन तत्र प्लूतत्वं स्यात्। यदि नकारोच्चारणं न क्रियते तदा अत्र संयोग संज्ञा न भवति। संयोग संज्ञायाः अभावे संयोगे गुरु इति सूत्रेण गुरु संज्ञा न स्यात्, तथा च गुरोरन्धृतः इति सूत्रेण प्लूतत्वं न भवति। अतः प्लूतत्व संपादकतया ङसिङ्योः स्मात् स्मिनौ इति शास्त्रबोधित स्मिन् घटक नकारस्य चारितार्थ्यं वर्तते। अतः नकारोच्चारण सामर्थ्यात् सर्वस्मिन् इत्यत्र न लोपः इति वक्तुं न शक्यते। तथा च सर्वस्मिन् इत्यत्र नकारलोपापत्तिः भवतां पूर्वपक्षिणां पक्षे तदवस्था। अतः न लोपः अतिङः इति न्यासः कर्तुं न शक्यते। तथा च अहन् इत्यत्र न लोपः प्राप्त एव, तद्वारणाय धातुपर्युदासः कर्तव्यः। आचार्य वाक्यं किमस्ति? सर्वस्मिन् शयः, सर्वस्मिन् शयः, शयः शयः तालव्य शकारः एवं, सर्वस्मिन् शयः, तत्र सर्वस्मिन् शयः। अकारः प्लुतो वा? किं विकल्पेन भवति भो। गुरोरन्धृतः इति सूत्रेण विकल्पेन पर्यायेण प्लूतत्वम् एवं।
गुरुसंज्ञा संयोगे परतः गुरुसंज्ञा तु जाता एव खलु। सत्यं सत्यम् अवगत तर्हि पर्यायेण सर्वस्यापि अचः प्लुतत्वम्। एवम् अवगतम् अवगतम्। तथा च पूर्वपक्षी अग्रिमां कोटिं कथयति यत् अत्र संयोगसंज्ञायाः दृष्ट्या नलोपस्य असिद्धत्वं वक्तुं न शक्यते, यतोहि नलोपः सुप्स्वर संज्ञा तुग्विधिषु कृति। संज्ञा विधौ नलोपस्य असिद्धत्वं वक्तुं न शक्यते। संज्ञा विधौ नलोपः सिद्ध एव भवति। एवंच अत्रापि संज्ञा एव विधातव्या वर्तते, तस्मात् नलोपः सिद्ध एव स्यात्। पूर्वत्र सिद्धमिति शास्त्रेण तस्य सिद्धत्वं प्रतिपादयितुं न शक्यते। अतः संयोग संज्ञायाः अभावात् संयोगे गुरु इति सूत्रेण गुरु संज्ञा न स्यात्। तथा च अत्र गुरोरन्द्रितः इति शास्त्रेण तस्य प्लुतत्वं प्रयोजनम् इति वक्तुं न शक्यते। अतः नकारोच्चारणं व्यर्थमेव। तत्सामर्थ्यात् नकारोच्चारण सामर्थ्यात् सर्वस्मिन् इत्यत्र नकार लोपापत्तिः नास्ति। अतः नलोपः अतिङ् इति न्यासकल्पेऽपि न दोषः। तथा च अहन् इत्यत्र नलोपस्य अप्राप्तत्वात् तद्वारणाय धातुपर्युदासः न कर्तव्यः। तर्हि उच्यते सिद्धान्तिना तस्य समाधानम् उच्यते यत् नलोपः सुप्स्वर संज्ञा तुग्विधिषु इति शास्त्रे संज्ञा शब्देन पद संज्ञाया एव ग्रहणात् संयोग संज्ञा दृष्ट्या तस्य नलोपस्य असिद्धत्वं भवत्येव। अतः इदानीं नलोपस्य संयोग संज्ञां प्रति नलोपस्य असिद्ध्य भावः नलोपः सुप्स्वर संज्ञा तुग्विधिषु कृति इति शास्त्रेण प्रतिपादयितुं न शक्यते। अतः संयोग संज्ञा स्यादेव। संयोगे परतः गुरु संज्ञायां प्लुतत्वं च प्रयोजनं भवति। तस्मात् नलोप सर्वस्मिन् इत्यत्र नकार लोपः तदवस्था एव। अतः तद्दोषवारणाय नलोपः अतिङः इति न्यासः न कर्तव्यः। प्रत्युत नलोपः प्रातिपदिकान्तस्य अयमेव न्यासः करणीयः। तथा च अहन् इत्यत्र नलोपः प्राप्तः, तद्वारणाय धातुपर्युदासः आवश्यकः। तदनन्तरम् अग्रिमा कोटि। मयंक जी कति कोटयः अभवन्? इदानीं 10वीं कोटिः भविष्यति। कालः अस्ति। इदानीम् अग्रिमा कोटि यत् धातुपर्युदासाभावे नलोपस्यापत्तिः किमर्थं दीयते, सुबुत्पत्तिः कथं नोच्यते? यतोहि सुबुत्पत्तिः एव प्रथमतः वक्तव्या इति पूर्वपक्षिणाम् आशयः। कथं? तर्हि उच्यते लादयः इत्युक्ते लकाराः पुत्रीयति राजीयति इत्यादौ चरितार्थाः। राजीय पुत्रीय इत्यादीनां प्रातिपदिक संज्ञायाः आपत्तिः नास्ति। यतोहि प्रत्ययान्त एव वर्तते। तत्र प्रत्ययान्त तदादि पर्युदासेन तस्य प्रातिपदिकत्वं न भवति, अपितु
धातु संज्ञा एव भविष्यति सनाद्यन्ता धातवः। तस्मात् धातोः वर्तमाने लट् इति सूत्रेण लडादयः प्रवर्तन्ते। एवञ्च पुत्रीयति इत्यत्र लडादयः सावकाशाः। श्रियौ इत्यत्र यङ् संपादक यङ् अचिस्नु धातु भ्रुवां यवोः यङ्गुवङ्गौ इति सूत्रेण यङ् संपादकतया भूवादयः धातवः इति सूत्रेण धातु संज्ञा सावकाशा वर्तते। एवञ्च अन्यत्रान्यत्र लब्धावकाशयोः धातु संज्ञापि अन्यत्र सावकाशा वर्तते, लादयः अपि सावकाशाः वर्तन्ते। इदानीं हन् इत्यस्य धातु संज्ञापि स्यात् अथ च प्रातिपदिक संज्ञापि स्यात्। यतोहि भूवादयो धातवः इति सूत्रं कडारा कर्मधारयः इत्यतः प्राग न वर्तते। इत्युक्ते धातु संज्ञा आकडारीय संज्ञा नास्ति। तर्हि कडारा कर्मधारयः इत्यतः प्राक् एकस्यैव एका संज्ञा। तर्हि धातु संज्ञायाः प्रातिपदिक संज्ञया सह न विरोधः। अतएव धातु संज्ञा समानाधिकरणा प्रातिपदिक संज्ञापि भवति। श्रियौ इत्यत्रैव क्षियो दीर्घात् भुवौ अत्र यङादेश वङादेश संपादनाय धातु संज्ञा अपेक्षते, स्वादित्पत्त्यर्थं च प्रातिपदिक संज्ञा अपेक्षते। अतएव कृत ग्रहणस्य विध्यर्थत्वम् उक्तं। लिट् लिह दुह इत्यादौ धातुत्वमपि अस्ति, प्रातिपदिकत्वमपि अस्ति। एवञ्च आकडारीय संज्ञायाः बहिर्भूतत्वात् अत्र हन् इत्यस्य धातु संज्ञापि अस्ति, प्रातिपदिक संज्ञापि अस्ति। तर्हि स्वादयः धातु संज्ञायाः अप्राप्ति योग्य स्थले रामः इत्यादौ स्वादयः चरितार्थाः। प्रातिपदिक संज्ञायाः अप्राप्ति स्थले पुत्रीयति इत्यादौ लडादयः तिवादयश्च सावकाशाः। इदानीं हन् इत्यस्य धातु संज्ञापि प्रातिपदिक संज्ञापि। एवञ्च इदानीं हन् इत्यस्मात् लादयः स्युः स्वादयो वा तर्हि विप्रतिषेधे परं कार्यम्। परत्वात् अत्र स्वादयः एव स्युः। यतोहि वर्तमाने लट् तिप्तस्थि इति सूत्रापेक्षया स्वौजस् इति शास्त्रं परं वर्तते। वर्तमाने लट् तिप्तस्थि इत्यादि तृतीयाध्याये स्वौजस् इति शास्त्रं तु ततः परम अस्ति। अतः अत्र परत्वात् राहुल जी, उत्तम जी, उत्तम जी, आम आचार्य, परत्वं विप्रतिषेधः अवगतं न वा? सूर्यस्थिति परम वर्तते। न न न, विप्रतिषेधः इत्युक्ते अन्यत्रान्यत्र लब्धावकाशयोः युगपद एकस्मिन् लक्ष्ये प्राप्तिः विप्रतिषेधः। तर्हि अधुना स्वादयः कुत्र लब्धावकाशाः? रामः इत्यत्र, यत्र धातु संज्ञायाः प्राप्तिः न वर्तते। तिवादयः लादयश्च कुत्र सावकाशाः? पुत्रीयति इत्यत्र प्रातिपदिक संज्ञायाः अप्राप्ति योग्य स्थले। एवं खलु? एवञ्च अन्यत्रान्यत्र लब्धावकाशयोः स्वादितिवाद्योः युगपद एकस्मिन् लक्ष्ये प्राप्तिः वर्तते।
हन् इत्यस्य धातु संज्ञायां प्रातिपदिक संज्ञायां वा प्रातिपदिक संज्ञायां च लादयः अपि प्राप्नुवन्ति स्वादयः अपि प्राप्नुवन्ति। तथा च अत्र परत्वात् स्वादित्पत्तिः एव दर्शनीया आसीत्, किन्तु लादित्पत्तिं स्वीकृत्य धातु पर्युदासस्य प्रयोजनं भवद्भिः अहन् इत्यत्र न लोपः मा भूत् इत्युक्तम्। तन्न सम्यक्। तर्हि तस्य समाधानं सिद्धान्ती ददाति यत् संज्ञा विषये कार्यकालपक्षः यथोद्देशपक्षः इति द्वौ पक्षौ स्तः। तत्र कार्यकालपक्षे संज्ञाशास्त्राणाम् आवृत्तिं कृत्वा विधिशास्त्रेण साकं विधिप्रदेशे एकवाक्यता भवति। तथा च इदानीं भूवादयो धातवः इति संज्ञाशास्त्रं तस्य कार्यकालपक्षे आवृत्तिं कृत्वा वर्तमाने लट् इत्यत्रापि एकवाक्यता एवं च तिवादि विधौ अपि एकवाक्यता भवति। अचिस्नु धातु भ्रुवां यवोः यंगो अंगौ तत्रापि एकवाक्यता धातु संज्ञा अस्ति। एवं च आवृत्तभूतस्य भुवादयो धातवः इत्यस्य अचिस्नु धातु भ्रुवां यवोः यंगु अंगौ तत्र चारितार्थेपि वर्तमाने लट् इति विधिशास्त्र एकवाक्यतापन्नस्य भूवादयो धातवः इत्यस्य चारितार्थ्याभावेन स्वौ तिप्तश्झि इति विधिशास्त्र एकवाक्यतापन्नस्य भूवादयो धातवः इत्यस्य चारितार्थ्याभावेन तस्य निरवकाशत्वमेव स्यात्। भूवादयो धातवः इति संज्ञाशास्त्रैकवाक्यतापन्नं वर्तमाने लट् इति सूत्रं तिप्तश्झै इति सूत्रं च सर्वथा निरवकाशं स्यात्। कथम्? इदानीं पुत्रीयति इत्यत्र वर्तमाने लट् इति सूत्रेण लट् लकारः, किन्तु वर्तमाने लट् इति सूत्रे धातोः इत्यस्य अधिकारात् कार्यकालपक्षे तत्र धातु संज्ञा विधायकं सूत्रं सनाद्यन्ता धातवः इत्यस्य एकवाक्यता वर्तते, न तु भूवादयो धातवः इत्यस्य। एवं च यद्यपि सनाद्यन्ता धातवः इति धातु संज्ञा विधायक शास्त्रैक वाक्यतापन्नस्य वर्तमाने लट् तिप्तश्झि इत्यादि शास्त्रस्य चारितार्थ्य संभवेपि भूवादयो धातवः इति संज्ञा विधायक शास्त्रैक वाक्यतापन्नस्य वर्तमाने लट् इति शास्त्रस्य तिप्तश्झि इति शास्त्रस्य न चारितार्थ्य संभवः। अतः तिप्तश्झि इति सूत्रं निरवकाशत्वात् स्वौजस् इति सूत्रं बाधते। यद्यपि परत्वात् स्वादिः प्राप्तः किन्तु अपवादत्वात् तिवादिरेव प्राप्नोति। परनित्यान्तरंगापवादानाम् उत्तरोत्तरं बलीयः। अपवाद शास्त्रस्य सर्वतो बलवत्वेन अत्र तिवादिभिः स्वादीनां बाधात् तिवादि प्रत्ययानाम् एव प्राप्तिः अस्ति। तस्मात् अहन् इत्यत्र सुबुत्पत्तिम् अनुक्त्वा न लोपापत्तिरेव अस्माभिः सिद्धान्तिभिः दीयते। तदा
पूर्व पक्षी आशंकते यत् अहन् इत्यत्र भवद्भिः यथोद्देश पक्षे दोषः दत्तः, कार्यकाल पक्षे दोषः नास्ति। यतोहि कार्यकाल पक्षे यदा कार्यं तदा संज्ञा, तर्हि अहन् इत्यत्र यदा नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपः विधातव्यः वर्तते, तर्हि अहन् इत्यत्र तिवादि उत्पत्तौ सत्यामेव पदसंज्ञायाः सत्वात् पदसंज्ञायां जातायां नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपः प्राप्तः, तदा तदानीम् अहन् इत्यस्य प्रातिपदिक संज्ञा वक्तव्या। किन्तु प्रातिपदिक संज्ञा न संभवति, यतोहि कार्यकाल पक्षे अहन् इति प्रत्ययान्त तदादिरेव वर्तते, न तु प्रत्ययान्त तदादि भिन्नः। एवञ्च कार्यकाल पक्षे प्रत्ययान्त तदादि पर्युदासस्य सत्वेन अहन् इति कार्यकाल पक्षे अहन् इत्यस्य प्रातिपदिक संज्ञा न स्यात् प्रत्ययान्त तदादि पर्युदासस्य सत्वात्, अर्थवत् सूत्रे सत्वात्। तथा च एकेन पक्षेन यदि इष्ट सिद्धिः तर्हि अपरेण पक्षेन दोषदानम् अयुक्तम्। तर्हि कार्यकाल पक्षे यदि प्रयोगस्य सिद्धिः अहन् इत्यत्र नकारलोपाभावः सिद्ध्यति चेत् यथोद्देश पक्षे दोषदानं नोचितम् इति पूर्वपक्षी तथा च धातु पर्युदासः व्यर्थ एव। तदा तस्य समाधानं सिद्धान्ती वदति यत् नङि सम्बुद्ध्योः इति निषेधेन इदं ज्ञायते यत् प्रत्यय लोपे प्रत्यय लक्षणम् इति शास्त्रेण लुप्यमान प्रत्ययमादाय प्रत्ययान्त तदादि पर्युदासः न प्रवर्तते। नङि सम्बुद्ध्योः इति निषेधेन ज्ञाप्यते। कथं? ङि परतः सम्बुद्धि परतः नकार लोपाभावाय नङि सम्बुद्ध्योः इति सूत्रं विहितं वर्तते। तर्हि इदानीं राजन्, हे राजन्, अत्र नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नलोपः प्राप्नोति, तस्य निषेधाय नङि सम्बुद्ध्योः इति सूत्रं वर्तते। इदानीं सिद्धान्ती कथयति यत् अत्रापि प्रत्यय लोपे प्रत्यय लक्षणम् इति शास्त्रेण लुप्यमान सुप्रत्ययमादाय राजन् इत्यस्य प्रत्ययान्त तदादित्वादेव कार्यकाल पक्षे प्रातिपदिक संज्ञा न स्यात्। एवञ्च प्रातिपदिकत्वाभावादेव नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपस्य अप्राप्तत्वात् सम्बुद्धि परतः नकार लोपाभाव संपादनाय नङि सम्बुद्ध्योः इति सूत्रं व्यर्थम्। तदेव व्यर्थीभूय ज्ञापयति यत् प्रत्यय लोपे प्रत्यय लक्षणम् इति शास्त्रेण लुप्यमान प्रत्ययमादाय प्रत्ययान्त तदादि पर्युदासः न प्रवर्तते। अतएव राजा इत्यत्र नकार लोपः सिद्धः, अन्यथा राजा इत्यत्र नकार लोपः अपि न स्यात्। राजान् इत्यवस्थायां लुप्यमान सुप्रत्ययमादाय राजान् इत्यस्य कार्यकाल पक्षे प्रत्ययान्त तदादित्वात् प्रातिपदिक संज्ञायाः अप्राप्तत्वेन नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपः नैव स्यात्। तथा च राजा इत्यादि प्रयोगाणामपि भवतां पूर्वपक्षिणां नये सिद्धि न स्यात्। अतः नङि सम्बुद्ध्यो इति शास्त्रेण इदं ज्ञाप्यते यत् प्रत्यय लोपे प्रत्यय लक्षणम् इति शास्त्रेण लुप्यमान प्रत्ययमादाय
प्रत्ययान्त तदादि पर्युदासः न प्रवर्तते। अतः अहन् इत्यस्य प्रातिपदिकत्वम् अस्त्येव, तथा च प्रातिपदिकावयवत्वात् नकारलोपः प्राप्त एव। तद्दोषवारणाय धातुपर्युदासः कर्तव्यः। तदनन्तरं पूर्वपक्षी कथयति इति अग्रिमा कोटि। अहन् इत्यत्र इत्यस्य प्रातिपदिक संज्ञायाः अभावः अकृत व्यूहाः पाणनीयाः इति परिभाषया उच्यते। कथं? हन् तिवाद्युत्पत्तेः प्रागेव हन् इत्यस्य भवद्भिः प्रातिपदिक संज्ञा भीता, किन्तु इदानीं प्रातिपदिक संज्ञा भवितुं नार्हति। कथं? यतोहि यदा प्रातिपदिक संज्ञा विधीयते तदा हन् इति प्रत्यय भिन्नम अस्ति, प्रत्ययान्त तदादि भिन्नम वर्तते, अर्थवत् शब्द स्वरूपम अस्ति इति कृत्वा तस्य प्रातिपदिक संज्ञा धातु परिउदासा भावे। किन्तु प्रातिपदिक संज्ञायाः संपादनानन्तरं हन् इत्यस्मात् धातोः वर्तमाने लट् इति सूत्रेण लट् प्रत्ययः भविष्यति। तदा हन् ल अयं प्रत्ययान्तः भविष्यति। प्रत्ययान्त तदादि भिन्नो वा? उत्तम जी, प्रत्ययान्तः भविष्यति। प्रत्ययान्तः भविष्यति। एवञ्च निमित्तं विनाशोन्मुखं दृष्ट्वा, प्रातिपदिक संज्ञायाः निमित्तं वर्तते प्रत्ययान्त तदादि भिन्नत्वं, तस्य विनाशकं वर्तते प्रत्ययान्त तदादित्वं। तर्हि निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति पाणनीयाः। अतः अकृत व्यूहाः पाणनीयाः इत्यनया परिभाषया तिवाद्युत्पत्तेः प्रागेव हन् इत्यस्य प्रातिपदिक संज्ञा न भविष्यति। एवञ्च अहन् इत्यत्रापि प्रातिपदिकत्वस्य असत्वात् न लोपः प्रातिपदिकान्तस्य इति सूत्रेण नकार लोपस्य आपत्तिः न वर्तते। तद्वारणाय धातु पर्युदासः न कर्तव्यः। तदा सिद्धान्ती वदति यत् अकृत व्यूहाः पाणनीयाः अस्याः परिभाषायाः किंचित् फलं न वर्तते। अतः फलाभावात् इयं परिभाषा न स्वीक्रियते। तथा च अस्याः परिभाषायाः असत्वादेव हन् इत्यस्य प्रातिपदिक संज्ञायां कर्तव्यतायां प्रवृत्तिः न भविष्यति। तथा च हन् इत्यत्र प्रातिपदिकत्वम् आगतमेव, तद्दोषवारणाय धातु पर्युदासः कर्तव्यः। तदा पूर्वपक्षी अग्रिमां कोटिं कथयति। भवन्तः कोटिं कथयति इत्युक्ते अधुना पूर्वपक्षी अपि कल्पितः वर्तते, सिद्धान्ती अपि कल्पितः वर्तते। केवलं शास्त्रे यत्र तत्र ये विचाराः वर्तन्ते स्वमनसा संयोज्य अत्र भवतां पुरतः उपस्थापयामि। तदा पूर्वपक्षी कथयति अकृत व्यूहाः पाणनीयाः अस्याः परिभाषायाः सेदुषः इति फलं वर्तते। सेदुषः इति फलं न संभवति इति नागेशभट्टाः, किन्तु ये टीकाकाराः वर्तन्ते ते प्रतिपादयन्ति यत् अधुना अस्याः परिभाषायाः फलं नास्ति इति नागेशस्य कथनम् असङ्गतम्। यतोहि सेदुषः इति फलम् अस्याः अकृत व्यूहाः पाणनीयाः अस्याः परिभाषायाः फलं भवितुमर्हति। एवमेव
सुस्थितिः सौस्थितिः। अतः इयम् अस्याः फलं कथं भवितुमर्हति इति परिभाषेन्दुशेखरे टीकायां भवद्भिः द्रष्टव्यं। तत् न प्रतिपाद्यते, इतोपि विचाराः अवशिष्टाः वर्तन्ते। केवलं भवतां ज्ञानार्थं यत् टीकाकृद्भिः अकृतव्यूहाः पाणनीयाः अस्याः परिभाषायाः प्रयोजनं वर्तते। अतः फलाभावात् इयं परिभाषा नाङ्गीकर्तव्या इति वक्तुं न शक्यते। सेदुषः सौस्थितिः इत्यादीनि प्रयोजनानि अस्याः परिभाषायाः वर्तन्ते। तस्मात् इयं परिभाषा निष्फला अपितु सफला। अतः इदानीं हन इत्यस्य प्रातिपदिक संज्ञायां कर्तव्यतायाम् अस्याः परिभाषायाः प्रवृत्तिर्भविष्यति। तथा च अहन् इत्यत्र प्रातिपदिकत्वस्य असत्वात् तत्र प्रातिपदिकत्वाभावस्य सत्वात् तत्र नलोपस्य अप्राप्तत्वेन तद्दोष नलोपापत्तिवारणाय धातुपर्युदासः नावश्यकः। तदानीं सिद्धान्ती कथयति यत् सत्यं यत् अस्याः परिभाषायाः प्रयोजनं यद्यपि प्रतिपादितं वर्तते, तथापि लक्ष्यानुरोधात् सर्वाः अपि परिभाषाः अनित्याः। एवञ्च परिभाषायाः अनित्यत्वेन अत्र न प्रवृत्तिः। व्यूहाः पाणनीयाः इयमपि परिभाषा अनित्या। अतः परिभाषायाः अनित्यत्वात् अत्र न प्रवृत्तिः। तदा पूर्वपक्षी कथयति यत् परिभाषायाः अनित्यत्वम् इत्युक्ते इष्टस्थले प्रवृत्तिः अनिष्टस्थले अप्रवृत्तिः। तर्हि किं परिभाषायाः प्रवृत्तिं कृत्वा दोषः दातव्यः वर्तते? यदि परिभाषायाः प्रवृत्तिं कृत्वा दोषः आपादनीयः तर्हि सा परिभाषा तत्र न प्रवर्तते। तत् परिभाषायाः अनिष्टस्थलमेव। इदानीम् अकृतव्यूहाः पाणनीयाः अस्याः परिभाषायाः अप्रवृत्तिं कल्पयित्वा हन इत्यस्य प्रातिपदिक संज्ञां विहाय तत्र यदागम परिभाषया अहन् इत्यत्र प्रातिपदिकत्वं चानीय न लोपः आपाद्यते भवद्भिः, तर्हि दोषदानाय परिभाषायाः अनित्यत्वं न स्वीकर्तव्यम्। दोषदानाय परिभाषा न प्रवर्तते इति तु न, दोषः यथा न स्यात् तदर्थमेव खलु परिभाषा प्रवर्तते। तर्हि अकृतव्यूहाः पाणनीयाः अस्याः परिभाषायाः अनित्यत्वेपि हन् इत्यस्य प्रातिपदिक संज्ञायां कर्तव्यतायां तस्याः परिभाषायाः इष्टस्थलमिदं वर्तते। अतः अत्र परिभाषा अवश्यं प्रवर्तयिष्यते। तस्मात् न दोषः धातुपर्युदासः व्यर्थ एव। तदा सिद्धान्ती कथयति यत् इदानीं यद्यपि प्रातिपदिक संज्ञायाः निमित्तं विनाशोन्मुखं वर्तते, तथापि कैयटाचार्याणां भविष्यति किंचित् अनेन प्रयोजनम् इति ज्ञानमात्रेण अधुना तस्य निमित्तं विनाशोन्मुखम् अस्ति न वा इति सर्वम् अनालोच्य भविष्यति किंचित् अनेन प्रयोजनम् इति ज्ञानमात्रेणैव प्रातिपदिक संज्ञा भविष्यति। तथा च दोषः अस्त्येव। तर्हि उच्यते प्रातिपदिक संज्ञा भविष्यति किन्तु अग्रे तु प्रातिपदिक संज्ञायाः बाधः सेत्स्यति। तर्हि सिद्धान्ती वदति यत् प्रातिपदिक संज्ञायां कर्तव्यतायाम् अकृत व्यूहाः पाणनीयाः इयं परिभाषा न प्रवर्तते इत्यत्र धातु पर्युदास एव भगवतः सूत्रकारस्य अभिप्रेतः वर्तते। अतः धातु पर्युदास सामर्थ्यादेव अत्र परिभाषायाः प्रवृत्तिः नाङ्गीकरिष्यते। तस्मात् हन् इत्यस्य यथोद्देश्य पक्षे प्रातिपदिक संज्ञा स्यादेव।
एवञ्च यदागम परिभाषया अहन् इत्यत्रापि प्रातिपदिकत्वं स्यात् तस्य अन्तावयवस्य नकारस्य न लोपः प्रातिपदिकान्तस्य इति सूत्रेण न लोपः स्यात् तद्दोषवारणाय धातुपर्युदासः आवश्यकः इति सूत्रकारमतम्। भाष्यकाराणां तु किञ्चित् पृथक् मतमस्ति। इदानीं कालः अधिकः यापितः, अतः एतावदेव उक्त्वा यदि विदुषां एतावदेव उक्त्वा अत्र व्याख्यानं समापयामि। इतः परं यदि विदुषां काचित् जिज्ञासा वर्तते, कश्चन प्रश्नो वा अस्ति, तर्हि कृपया वदन्तु। आचार्याः एतावत् चतुर्दशी कोटिः सम्पन्ना जाता। तर्हि 80 कोटयः पूर्वम् आसन्, अधुना 14 कोटयः अद्य अभवन्। तर्हि आहत्य 94 कोटिः। तर्हि 10 कोटयः श्वः वक्ष्यन्ते, तदा 100 कोटिः भविष्यति। सैकत जी? आम्, 6 कोटयः अवशिष्टाः। 10 वक्ष्यामि, चिन्ता मास्तु। श्वः 10 कोटयः वक्ष्यन्ते। तर्हि प्रश्नः अस्ति चेत् वदन्तु। ममापि पाठः भवति गुरुचरणानां, तस्मात् समापयामि, अन्यथा अद्य कर्तुं शक्यते। मीमांसा पाठः ममापि भवति। नास्ति इति मन्ये आचार्य। तर्हि समापयामि। आदिशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। स्वकीयां वाक्यपुष्पाञ्जलिं पूज्यानां गुरुचरणानां चरणारविन्दयोः समर्प्य अत्रैव विरमामि। सर्वान् विदुषश्च प्रणमामि। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।